ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नैष्कर्म्य सिद्धौ अवतरणिका भागः इदानीं विचार्यमाणो वर्तते। आब्रह्मस्तम्भपर्यन्तैः सर्वप्राणिभिः सर्वप्रकारस्यापि दुःखस्य स्वरसत एव जिहासितत्वात् तन्निवृत्त्यर्था प्रवृत्तिरस्ति स्वरसत एव। एतावत्पर्यन्तं ग्रन्थस्य अधिकारी उपपादितो भवति। ततः परं ग्रन्थस्य विषयप्रयोजने उपपाद्येते। दुःखस्य च देहोपादानैकहेतुत्वात् देहस्य च पूर्वोपचितधर्माधर्ममूलत्वात् अनुच्छित्तिः। तयोश्च विहितप्रतिषिद्धकर्ममूलत्वात् अनिवृत्तिः। कर्मणश्च रागद्वेषास्पदत्वात् रागद्वेषयोश्च शोभनाशोभनाध्यासनिबन्धनत्वात् अध्यासस्य च अविचारितसिद्धद्वैतवस्तुनिमित्तत्वात् द्वैतस्य च शुक्तिकारजतादिवत् सर्वस्यापि स्वतःसिद्धाद्वितीयात्मानवबोधमात्रोपादानत्वात् अव्यावृत्तिः। एतावत्पर्यन्तं ग्रन्थः अस्माभिर्विचारितः इति मन्ये। अतः सर्वानर्थहेतुः आत्मानवबोध एव। एतेन किं सिद्धं भवति इति चेत् सर्वानर्थहेतुः संसारहेतुः आत्म अनवबोधः एव। आत्म अनवबोधः इत्युक्ते आत्माज्ञानम्, अज्ञानम्, अविद्या, अनवबोधः। अत्र अनवबोधशब्देन बोधाभावो न विवक्षितः, किन्तु भावरूपम् अज्ञानमेव विवक्षितम्। एवं दुःखस्य हेतुः आत्म अज्ञानम्। आत्माज्ञानम् इत्युक्ते आत्मविषयकम् अज्ञानम्। अज्ञानस्य विषयः आत्मा। आश्रयः अपि आत्मा एव।
तदेव संक्षेपशारीरककर्तृभिरुक्तम् आश्रयत्वविषयत्वभागिनी निर्विभागचितिरेव केवला। अज्ञानस्य आश्रयः अपि आत्मा, अज्ञानस्य विषयः अपि आत्मा एव। अज्ञानं कम् आश्रयमाश्रित्य वर्तते इति चेत् आत्मानम् एव आश्रित्य वर्तते। तस्य अज्ञानस्य विषयः कः इति चेत् आत्मा एव तस्य विषयः इति कृत्वा आत्मानवबोधः इत्युच्यते। एवं दुःखस्य उपादानम् आत्माज्ञानम्। तस्मात् यदि अस्माभिरात्यन्तिकी दुःखनिवृत्तिरपेक्षते तर्हि अज्ञाननिवृत्तिः सम्पादनीया भवति। तस्मात् दुःखनिवृत्तिरूपो मोक्षः अज्ञाननिवृत्तिम् अपेक्षते इत्येतत् एतावता ग्रन्थेन उपपादितं भवति। केषाञ्चिन्मते मोक्षो नाम दुःखनिवृत्तिमात्रम्। यथा नैयायिकैरुच्यते मोक्षः नाम आत्यन्तिकी दुःखनिवृत्तिः इति। किन्तु अस्मन्मते दुःखनिवृत्तिमात्रं न मोक्षो भवति, किन्तु सुखप्राप्तिरपि मोक्षस्य स्वरूपं भवति। आत्यन्तिकी दुःखनिवृत्तिः अपि च परमानन्दप्राप्तिः, एतद्द्वयम् अपि मिलित्वा मोक्षः इत्युच्यते। तस्मात् सुखप्राप्तिम् अधिकृत्यापि आचार्यो ब्रूते सुखस्य च अनागमापायिनः अपरतन्त्रस्य आत्मस्वभावत्वात् तस्य अनवबोधः पिधानम्। सुखस्य च अपि च सुखस्य अस्माभिः सुखम् अपि अपेक्षितं। कीदृशं सुखम् अपेक्षते? यत् ऐन्द्रियकं सुखं वर्तते तत् आगमापायी भवति। आगच्छति, यदा विषयः अस्माकं पुरतस्तिष्ठति तदा सुखम् आगच्छति, उत्पद्यते। किन्तु यदा विषयः अपगच्छति, विषये अपगते सति सुखमपि गच्छति। तस्मात् वैषयिकं सुखम् आगमापायी भवति। अस्माभिः तादृशं सुखं नेष्यते। तादृशेन सुखेन
अस्माकं तृप्तिर्न भवति तर्हि कीदृशं सुखम् अस्माभिरपेक्षते इति चेत् अनागमापायि सुखम्। तस्मादेवोच्यते अनागमापायिनः सुखस्य। यत् अनागमापायि सुखं वर्तते इत्युक्ते नित्यं सुखं, शाश्वतं सुखम्, अपि च अस्माभिः अपरतन्त्रं सुखम् इष्यते। वैषयिकं सुखं परतन्त्रं भवति। विषयम् आश्रित्य तिष्ठति। विषयतन्त्रं भवति तत्सुखम्। किन्तु अस्माभिस्तादृशं सुखं नापेक्षते। यत् सुखं पराधीनं वर्तते, परतन्त्रं वर्तते, तादृशं सुखम् अस्माकं नेष्टम्। किन्तु यत् अपरतन्त्रं सुखं, सुखस्य कृते कञ्चित् आश्रित्य न स्थातव्यम् अस्माभिः। तादृशं यत् सुखं वर्तते तत् अस्माकम् इष्टम्। तस्मादेवोक्तम् अपरतन्त्रस्य इति। आगमापायिनः अपरतन्त्रस्य सुखस्य। ईदृशम् एव सुखं परमसुखं, परमानन्दः इत्युच्यते। ईदृशं सुखं बाह्ये विषये नास्ति। तर्हि क्व प्राप्यते, कुत्र प्राप्यते इति चेत् तत्सुखम् आत्मनः स्वरूपभूतम्, आत्मस्वभावत्वात्। परमानन्दः, परमं सुखम् आत्मनः स्वरूपमेव। तदस्माकं क्वचिदन्यत्र प्राप्तव्यं नास्ति। अस्माकं स्वरूपमेव। स्वरूपभूतत्वात् तन्नित्यप्राप्तमेव भवति। तथापि कुतः तादृशस्य सुखस्य अभावः अस्माभिरनुभूयते इति चेत् तत्र अज्ञानं तस्य सुखस्य पिधायकं भवति। तस्य अनवबोधः पिधानम्। अनवबोधः इत्युक्ते अज्ञानं। पूर्वोक्तः आत्मानवबोधः। यः आत्मानवबोधः दुःखस्य कारणं भवति, अनर्थहेतोः अनर्थहेतुर्भवति। यः अनवबोधः पूर्वम् अनर्थहेतुत्वेन उपपादितं, सः एव अनवबोधः आत्मनः स्वरूपभूतस्य सुखस्य पिधानं भवति, आवरणं भवति, आवारकं भवति। आत्मनः स्वरूपम् आवृणोति। इत्युक्ते अज्ञानस्य कार्यद्वयं भवति। प्रथमतः तदज्ञानम् आत्मनः स्वरूपभूतं सुखम् आवृणोति। ततः परं तस्मिन्नेव आत्मनि दुःखम् अपि जनयति, सर्वान् अनर्थान् अपि जनयति।
तस्मात् तस्य अज्ञानस्य शक्तिद्वयं वर्तते इति आचार्या निगदन्ति। आवरणशक्तिः विक्षेपशक्तिश्चेति। आत्मनः अज्ञानस्य आवरणशक्तिः आत्मनः सुखस्वरूपम् आवृणोति। विक्षेपशक्तिः सर्वान् अनर्थान् उत्पादयति। एवं सः एव अनवबोधः संसारस्य कारणं भवति। अतः तस्य अत्यन्तोच्छित्तौ अशेषपुरुषार्थपरिसमाप्तिः। तस्मात् तस्य अनवबोधस्य आत्मानवबोधस्य अत्यन्तोच्छित्तौ अज्ञानस्य नाशे सत्येव आत्यन्तिके नाशे सत्येव अशेषपुरुषार्थपरिसमाप्तिः। अशेषपुरुषार्थः इत्युक्ते मोक्षः, मोक्षप्राप्तिर्भवति। यस्मात् संसारस्य कारणम् अज्ञानमेव, तस्मात् अज्ञानस्य उच्छित्तिरेव मोक्षस्य मार्गं भवति, मोक्षस्य उपायो भवति। तस्मात् यदि मोक्षः इष्यते तर्हि अज्ञानस्य निवृत्तिः करणीया। अज्ञानस्य निवृत्तिः कथं स्यात्? केनचित् कर्मणा स्याद्वा इति चेत् कर्मणा अज्ञानस्य निवृत्तिर्न भवति। अविरोधित्वात् कर्म अज्ञानस्य विरोधी न भवति। तस्मात् कर्मणा अज्ञानस्य निवृत्तिः न साध्या भवति। तस्मात् अज्ञानस्य निवृत्त्यर्थं कः उपायः इति चेत् उच्यते अज्ञाननिवृत्तेश्च सम्यग्ज्ञानस्वरूपलाभमात्रहेतुत्वात् तदुपादानम्। अज्ञाननिवृत्तेः उपायः कः इत्येतदाचार्यैरुच्यते सम्यग्ज्ञानस्वरूपलाभमात्रहेतुत्वात्। सम्यग्ज्ञानम् इत्युक्ते परमात्मनः ज्ञानं, परमात्मज्ञानं। ज्ञानम् एव अज्ञाननिवृत्तेः उपायः। तत्कुतः ज्ञानमेव अज्ञानविरोधी भवति। ज्ञानमेव अज्ञानस्य विरोधी भवति। तस्मिन् विरोधिनि सत्येव अज्ञानं निवर्तते। यावत्पर्यन्तम् अज्ञानस्य विरोधी नोत्पद्यते तावत्पर्यन्तम् अज्ञानं न निवर्तेत। यथा अंधकारः रात्रौ यः अंधकारो वर्तते तत्
सः अंधकारः कस्यचित् कर्मणः अनुष्ठानान् न निवर्तते। यत्किंचित् कर्म भवद्भिरनुष्ठीयताम् तेन कर्मणा अज्ञानस्य निवृत्तिः कथञ्चिन्न भवितुमर्हति। न अज्ञानस्य न अंधकारस्य निवृत्तिरपि कथञ्चिन्न भवितुमर्हति। मया दृष्टान्तः उच्यते। दृष्टान्ते अंधकारः स्वीक्रियताम्। अंधकारस्य निवृत्तिः केनचिदपि कर्मणा कथञ्चिदपि न भवितुमर्हति। तत्र कः उपायः इति चेत् अंधकारस्य विरोधी प्रकाशः यदा तत्र उत्पद्यते, कस्यचित् प्रदीपस्य प्रज्वालनेन दीपप्रज्वालनेन यदा प्रकाशः उदेति, प्रकाशः उत्पद्यते, सः प्रकाशः अंधकारस्य विरोधी भवति। तदा झटित्येव अविलम्बेन एव अंधकारो नश्यति। यदा प्रकाशः उदेति तत्र प्रकाशेन किंचित् अन्यत् करणीयं न भवति। प्रकाशेन कश्चिदन्यः व्यापारः न करणीयो भवति। यदा प्रकाशस्य स्वात्मलाभो भवति, इत्युक्ते प्रकाशः अस्तित्वं प्राप्नोति, यदा सत्तां प्राप्नोति तदा एव अंधकारस्य निवृत्तिर्भवति। इत्युक्ते उत्पत्ति भिन्नः कश्चन व्यापारः प्रकाशस्य नापेक्षते। प्रकाशस्य उत्पत्तिः एव अंधकारनिवृत्तये पर्याप्ता भवति। प्रकाशस्य उत्पत्तिरेव अंधकारस्य निवृत्तये पर्याप्ता भवति। प्रकाशेन अन्यः कश्चन व्यापारः न करणीयो भवति। तथैव यदा आत्मज्ञानम् उत्पद्यते तदा आत्मज्ञानस्य उत्पत्तिमात्रेण अज्ञानस्य निवृत्तिर्भवति। ज्ञानादूर्ध्वं ज्ञानस्य कश्चित् अन्यः व्यापारः नापेक्षते। तदेव उच्यते सम्यग्ज्ञानस्वरूपलाभमात्रहेतुत्वात्। सम्यग्ज्ञानस्य स्वरूपलाभः इत्युक्ते उत्पत्तिः यदा भवति तदा एव अज्ञानं नश्यति। इत्युक्ते सम्यग्ज्ञानस्य स्वरूपलाभः एव अज्ञाननिवृत्तेः हेतुर्भवति। तस्मात् तदुपादानं सम्यग्ज्ञानस्य उपादानं क्रियते। सम्यग्ज्ञानम् अस्माभिः उपादीयते। सम्यग्ज्ञानार्थम् अस्माभिः प्रयत्यते। अशेषानर्थहेतु आत्मानवबोधविषयस्य च अनागमिक प्रत्यक्षादिलौकिकप्रमाणाविषयत्वात्
वेदांतागमवाक्यादेव सम्यग्ज्ञानम्। अज्ञाननिवृत्तेः उपायः सम्यग्ज्ञानम्। इदानीं सम्यग्ज्ञानं कथं जन्यते? यत्किंचिदपि ज्ञानं प्रमाणाधीनं भवति। ज्ञानं किंचित् प्रमाणम् अपेक्षते। यथा कस्यचित् रूपस्य ज्ञानं चक्षुरिन्द्रियम् अपेक्षते, तत्र प्रत्यक्षमेव प्रमाणम्। तथैव आत्मज्ञानमपि किंचित् प्रमाणमपेक्षते। तत्र किं प्रमाणम् इति पृष्टे सति तत्र प्रत्यक्षादीनि प्रमाणानि न भवन्ति। कुतः? आत्मा निर्विशेषः। प्रत्यक्षादीनि प्रमाणानि सविशेषविषयकाणि भवन्ति। सविशेषे विषये एव प्रत्यक्षादीनां प्रमाणानां व्यापारो भवति। किन्तु निर्विशेषे आत्मनि प्रत्यक्षादीनि प्रमाणानि न व्याप्रियन्ते। तस्मात् आत्मा प्रत्यक्षादीनां विषयो न भवति। तदेवोच्यते अशेषानर्थहेतु आत्मानवबोधविषयस्य। अशेषानर्थहेतुः आत्मानवबोधः। अशेषानर्थहेतुः च असौ आत्मानवबोधः। अशेषानर्थहेत्वात्मानवबोधः। तस्य विषयः आत्मानवबोधविषयः। आत्मानवबोधस्य विषयः कः? आत्मा। तस्मात् अशेषानर्थहेत्वात्मानवबोधविषयस्य इत्युक्ते आत्मनः इत्यर्थः। आत्मा अज्ञानस्य विषयो भवति। इदानीम् अज्ञानं ज्ञानेन निवर्तते। कीदृशेन ज्ञानेन? येन केनचित् ज्ञानेन अज्ञानं न निवर्तेत। यथा मम घटाज्ञानं वर्तते इति चेत् घटाज्ञानस्य निवृत्तिः केन ज्ञानेन भवितुमर्हति? पुस्तकज्ञानेन अथवा पटज्ञानेन घटाज्ञानस्य निवृत्तिर्न भवति। घटाज्ञानस्य निवृत्त्यर्थं घटज्ञानम् एव अपेक्षते। इत्युक्ते यद्विषयम् अज्ञानं तत् तद्विषयकेण ज्ञानेन निवर्त्यते। यद्विषयकम् अज्ञानं तत् तद्विषयकेण ज्ञानेन निवर्त्यते इति नियमः।
घटविषयकम् अज्ञानं घटविषयकेण ज्ञानेन निवर्तते, पटविषयकम् अज्ञानं पटविषयकेण ज्ञानेन निवर्त्यते। तथैव अस्य आत्मानवबोधस्य निवृत्त्यर्थं कीदृशं ज्ञानमपेक्षितम् इति चेत् आत्मविषयकं ज्ञानमपेक्षितम्। तस्मादेव आचार्यैरुक्तम् अशेषानर्थहेत्वात्मानवबोधविषयस्य आत्मनः अनागमिकप्रत्यक्षादिलौकिकप्रमाणाविषयत्वात्। आत्मा अनागमिकप्रमाणानां विषयो न भवति। अनागमिकम् इत्युक्ते आगमभिन्नम्। आगमभिन्नस्य प्रमाणस्य विषयः आत्मा न भवति। आगमः इत्युक्ते वेदान्तवाक्यं विवक्षितम्। वेदान्तवाक्यभिन्नं किञ्चित् प्रमाणम् आत्मानं विषयीकर्तुं न पारयति। अनागमिकप्रमाणं कीदृशम् अनागमिकं प्रमाणं? प्रत्यक्षादिलौकिकप्रमाण प्रत्यक्षादिप्रमाणानि अनागमिकानि भवन्ति। प्रत्यक्षम्, अनुमानम्, उपमानम्, अर्थापत्तिः, अनुपलब्धिः, अपि च लौकिकः शब्दः, एतत् सर्वम् एतानि सर्वाण्यपि प्रमाणानि अनागमिकानि भवन्ति, आगमभिन्नानि भवन्ति। तस्मात् आत्मा तेषां विषयो न भवति। आत्मज्ञानम् एतैः प्रमाणैः न जन्यते। तर्हि आत्मनः ज्ञाने किं प्रमाणम् इति चेत् वेदान्तागमवाक्यादेव सम्यक् ज्ञानम्। वेदान्तागमवाक्यादेव गुरूपदिष्टवेदान्तवाक्यादेव सम्यक् ज्ञानं भवति। तस्मात् वेदान्तवाक्यानि अस्माभिर्विचार्याणि भवन्ति। अतः अशेषवेदान्तसारसङ्ग्रहप्रकरणम् इदम् आरभ्यते। अतः यस्मात् वेदान्तवाक्यम् एव आत्मज्ञाने प्रमाणं भवति, तस्मात् अशेषवेदान्तसारसङ्ग्रहप्रकरणम् इदं प्रकरणम् अशेषवेदान्तसारसङ्ग्रहभूतं भवति। अशेषाणां वेदान्तानां सारः, अत्र सारः इत्यनेन जीवब्रह्मैक्यरूपं वेदान्तस्य प्रमेयं विवक्षितम्। वस्तुतः वेदान्तेषु अन्येपि विषयाः सन्ति। सगुणब्रह्म उपासनाप्रकरणानि सन्ति वेदान्तेषु। किन्तु अस्मिन् ग्रन्थे सगुणब्रह्म न विचार्यते,
किन्तु निर्गुणं ब्रह्म मात्रम् अस्य ग्रन्थस्य विषयो भवति। अयमेव सारः इत्युच्यते। तस्य संग्रहः इत्युक्ते संक्षेपः। यत् वेदान्तेषु विस्तरेण प्रतिपादितं तस्य संक्षेपेण कथनम् अस्मिन् ग्रन्थे क्रियते। तस्मादेव इदं प्रकरणं भवति। प्रकरणस्य किञ्चित् लक्षणं वर्तते। तत्र व्याख्यानं दृश्यताम्। व्याख्यानं पठामः। अत्र 8मे पृष्ठे व्याख्यानं मया सर्वं न पठ्यते। क्वचित् क्वचित् यत्र अपेक्षितं तत्रैव व्याख्यानं पश्यामः। 8मे पृष्ठे इदानीं प्रकरणलक्षणम् उपपादयन् प्रकरणारम्भम् उपपादितम् उपसंहरति। इदानीं प्रकरणलक्षणम् उपपादयन् सम्बन्धकर्ता अस्मिन् ग्रन्थे प्रकरणलक्षणं वर्तते इत्येतत् उपपादयन्ति। अपि च प्रकरणारम्भम् उपपादितम् उपसंहरति। प्रकरणारम्भः प्रकरणस्य अधिकारी विषयः प्रयोजनम् एतत् सर्वं वर्तते इति प्रकरणारम्भः उपपादितः। तस्य उपसंहारः इदानीं क्रियते। अतो अशेषेति। अतः अशेषवेदान्तसारसंग्रहप्रकरणम् इदमारभ्यते इति। यतः उक्तरीत्या प्रयोजनादीनां सद्भावः साधनान्तरानधीनं च प्रयोजनम्। उक्तरीत्या प्रयोजनादीनां सद्भावः, प्रयोजनादयः वेदान्तस्य सन्ति। अपि च साधनानंतर अनधीनं च प्रयोजनम्। वेदान्तस्य यत् प्रयोजनं वर्तते तत् साधनान्तर अनधीनं भवति। अन्येन साधनेन न प्राप्यते। अतः इत्यर्थः। एतत् अतः इत्यस्य अयमर्थः। मूले अतः इत्यस्ति, तस्य अयमर्थः। अत्र अशेषवेदान्तशब्देन शास्त्रं दर्शितम्। शास्त्रम् अशेषवेदान्तः, अशेषवेदान्ताः इत्युक्ते शास्त्रं, वेदान्तशास्त्रं। तत्रापि निष्प्रपञ्चब्रह्मप्रतिपादकशास्त्रैकदेशेन सम्बद्धद्योतनाय सारग्रहणम्। तत्र सारशब्दः वर्तते। अशेषवेदान्तसार इति। सारग्रहणस्य किं प्रयोजनम् इत्युक्ते वेदान्ते ये प्रमेयाः सन्ति ते सर्वेपि अत्र न प्रतिपाद्यन्ते। किन्तु निष्प्रपञ्चब्रह्मप्रतिपादकशास्त्र एकदेशेन, शास्त्रस्य यः एकदेशो वर्तते, कश्चन अंशः वर्तते, वेदान्तशास्त्रस्य कश्चन एकदेशः। कीदृशः एकदेशः? निष्प्रपञ्चब्रह्मप्रतिपादकः सः एकदेशः। इत्युक्ते वेदान्तशास्त्रेषु यानि वाक्यानि निष्प्रपञ्चं ब्रह्म प्रतिपादयन्ति,
निर्गुणं ब्रह्म प्रतिपादयन्ति तैः वाक्यैरेव अस्य ग्रन्थस्य सम्बन्धो वर्तते। इत्युक्ते अयं ग्रन्थः तेषामेव वाक्यानां तेष्वेव वाक्येषु प्रतिपादितानामर्थानां संग्राहको भवति इत्यभिप्रायः। तस्मादेव सारग्रहणम्। अत्र उपासनाप्रकरणानि अस्मिन् ग्रन्थे नोच्यन्ते। सगुणब्रह्मविषये अस्मिन् ग्रन्थे न विचार्यते। तत्रापि विस्तरेण प्रतिपादितस्य संक्षेपेण प्रतिपादनं कार्यान्तरं दर्शयितुं संग्रहग्रहणम्। तत्र वेदान्तेषु निर्गुणं ब्रह्म विस्तरेण प्रतिपादितं वर्तते। तस्य अस्मिन् ग्रन्थे संक्षेपेण प्रतिपादनं क्रियते। तस्मात् वेदान्तस्य यत् कार्यं वर्तते तस्मात् अन्यत् किञ्चित् कार्यम् अनेन ग्रन्थेन सम्पाद्यते। इत्येतत् सिद्धं भवति। तदेव संग्रह शब्देन सूच्यते। सारसंग्रहः संग्रहशब्देन किं सूच्यते इति चेत् अस्य ग्रन्थस्य अन्यत् किञ्चित् कार्यं वर्तते इति। वेदान्ते अयमेव विषयः प्रतिपादितः, किन्तु वेदान्ते विस्तरेण प्रतिपादितः। अस्मिन् ग्रन्थे सः एव विषयः संक्षेपेण प्रतिपाद्यते इति संक्षेपः अस्य कार्यान्तरं भवति। तस्मात् अस्य ग्रन्थस्य प्रकरणलक्षणं वर्तते इत्येतद् उपपादितं भवति। अत्र प्रकरणलक्षणं किमिति चेत् शास्त्रैकदेशसम्बद्धं शास्त्रकार्यान्तरे स्थितम् आहुः प्रकरणं नाम ग्रन्थभेदं विचक्षणाः इति। शास्त्र एकदेशसम्बद्धं प्रकरणं किं भवति? प्रकरणग्रन्थः इति कीदृशः ग्रन्थः उच्यते चेत् सः ग्रन्थः शास्त्रस्य एकदेशेन सह सम्बद्धं स्यात्। समग्रेण शास्त्रेण सम्बन्धो न स्यात्, किन्तु शास्त्रस्य एकदेशेन अस्य ग्रन्थस्य सम्बन्धः स्यात्। अत्र अस्य ग्रन्थस्य शास्त्रस्य एकदेशेन सम्बन्धो वर्तते इत्येतत् सारशब्देन सूचितं भवति। सारशब्देन किं विवक्ष्यते इति चेत् अयं ग्रन्थः समग्रस्य वेदान्तशास्त्रस्य एकदेशभूतः यः निर्गुणब्रह्मप्रतिपादकः भागो वर्तते तेन अयं ग्रन्थः सम्बद्धो वर्तते। तस्मात् शास्त्रैकदेशसम्बद्धः अयं ग्रन्थः इति लक्षणस्य अयमंशः अस्मिन् ग्रन्थे उपपादितो भवति। अपि च शास्त्रकार्यान्तरे स्थितं शास्त्रस्य यत् कार्यं शास्त्रेण यत् कार्यं क्रियते तदपेक्षया अन्यत् किञ्चित् कार्यम् अस्य ग्रन्थस्य स्यात्। तदपि अस्य ग्रन्थस्य अस्ति। कथं? संग्रहः। संग्रहशब्देन लक्षणस्य अयं द्वितीयः अंशोऽपि सूचितो भवति। तत्र विस्तरेण प्रतिपादिताः विषयाः अस्मिन् संक्षेपेण प्रतिपाद्यन्ते इति कार्यान्तरम्। शास्त्रकार्यान्तरे स्थितं
ग्रंथभेदं तादृशं ग्रंथभेदं ग्रंथविशेषं विचक्षणाः प्राज्ञाः बुधाः विद्वांसः प्रकरणं नाम आहुः प्रकरणम् इत्याहुः ईदृशस्य ग्रंथस्य संज्ञा प्रकरणम् इति। अस्मिन् ग्रंथे प्रकरणलक्षणं वर्तते, तस्मात् अयं प्रकरणम् अयं ग्रंथः प्रकरणम् इति अवगन्तुं शक्यते। इदानीं प्रथमस्य श्लोकस्य सम्बन्धः आचार्यैरुच्यते। तत्र अभिलषितार्थप्रचयाय प्रकरणार्थसंसूत्रणाय च अयम् आद्यः श्लोकः। श्लोकं पठामः। खानिलाग्न्यब्धरित्र्यन्तम् खानिलाग्न्यब्धरित्र्यन्तम् स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदेन नमस्तस्मै हरये बुद्धिसाक्षिणे। तत्र इत्युक्ते प्रकरणे आद्यः श्लोकः, अयम् आद्यः श्लोकः प्रस्तूयते विरच्यते। तस्य किं प्रयोजनं, तस्य कः अर्थः इति चेत् तस्य तात्पर्यमुच्यते। आद्यस्य श्लोकस्य तात्पर्यमुच्यते। अभिलषितार्थप्रचयाय, प्रचयः नाम वृद्धिः, अभिलषितार्थस्य वृद्धिः। अभिलषितार्थः इत्युक्ते इष्टं प्रयोजनम्। आचार्यैः ग्रन्थकर्तृभिः यत् प्रयोजनम् इष्यते तदेव अभिलषितार्थः इत्युच्यते। अत्र अभिलषितार्थः कः इत्युक्ते आदौ प्रकरणस्य समाप्तिः, आरभ्यमाणस्य अस्य ग्रन्थस्य समाप्तिः अभिलषितार्थः। अयं ग्रन्थः निर्विघ्नेन समापनीयः इति एकः अभिलषितार्थः। केवलेन समापनेन पर्याप्तं न भवति। समाप्त्यनन्तरम् अयं ग्रन्थः योग्यैः शिष्टैः स्वीकार्यो भवति। शिष्टपरिग्रहः अप्यपेक्षितः, सोऽपि अभिलषितार्थः। ग्रन्थसमाप्तिः अपि च शिष्टैः अस्य ग्रन्थस्य परिग्रहः, एतद्द्वयम् अपि अभिलषितार्थशब्देन विवक्षितः।
तादृशस्य अभिलषितार्थस्य प्रचयाय वृद्ध्यर्थं प्राप्त्यर्थम् अपि च प्रकरणार्थसंसूत्रणाय अभिलषितार्थप्रचयाय प्रायः ग्रंथकर्तृभिः ग्रंथादौ मंगलाचरणम् अनुष्ठीयते। तस्मात् अयं मंगलश्लोकः, आद्यः श्लोकः मंगलश्लोकः। अपि च अस्मिन्नेव मंगलश्लोके अन्यदपि किञ्चित् प्रयोजनं सम्पाद्यते। प्रकरणार्थसंसूत्रणाय च प्रकरणस्य यः अर्थः, अस्मिन् प्रकरणे प्रतिपाद्यः यः अर्थो वर्तते तस्य संसूत्रणं नाम संक्षेपेण सूचनम्। अयमपि प्रथमस्य श्लोकस्य इदमपि प्रयोजनं भवति। च अयम् आद्यः श्लोकः तस्य इदं तात्पर्यम्। इदानीं श्लोकं पठित्वा विचारयामः। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः। अयं श्लोकः इष्टदेवता नमस्काररूपो वर्तते। ग्रंथकर्तॄणाम् इष्टदेवता श्रीहरिः। हरये नमः, तस्मै हरये नमः इति हरिः ग्रंथादौ नमस्क्रियते। सः हरिः एव वस्तुतः अस्य ग्रंथस्य विषयः इति ग्रंथस्य विषयोऽपि सूचितो भवति। कीदृशः हरिः इत्युक्ते यतः खानिलाग्न्यब्धरित्र्यन्तं जगत् स्रक्फणीव उद्गतम्। यतः यस्मात् हरेः इदं जगत्, कीदृशं जगत् इत्युक्ते खानिलाग्न्यब्धरित्र्यन्तं जगत्। खम् इत्युक्ते आकाशः, अनिलः, अग्निः, आपः। खं च अनिलः च अग्निः च आपः च धरित्री च खानिलाग्न्यब्धरित्रयः। धरित्र्यः खानिलाग्न्यब्धरित्र्यः इति द्वन्द्वसमासः। खानिलाग्न्यब्धरित्र्यः अन्तः। अन्तः इत्युक्ते स्वरूपं। यस्य तत् खानिलाग्न्यब्धरित्र्यन्तं जगत्। बहुव्रीहि समासः। यस्य जगतः स्वरूपं पंचभूतात्मकं भवति। तत्र टिप्पणी दृश्यताम्। नवमे पृष्ठे प्रथमा टिप्पणी दृश्यताम्। खानिलेति खञ्च अनिलश्च आपश्च
खञ्च अनिलः च अग्निः च आपः च धरित्री च खानिलाग्न्यब्धरित्र्यः इति द्वन्द्वसमासः। अत्र अन्तशब्दः स्वरूपवचनः। अन्तशब्दः स्वरूपवचनो भवति। द्वन्द्वः आदौ द्वन्द्वसमासः, ततः परं बहुव्रीहिसमासः। द्वन्द्वगर्भः बहुव्रीहिः। वस्तुतः अन्तशब्दः अवसानवाची भवति, अग्रवाची भवति। कुत्र अन्तशब्दः स्वरूपार्थः कुत्र प्रयुक्तो वर्तते इति आशङ्क्यते चेत् तस्य उत्तरमिदं। बृहदारण्यकोपनिषदि स्वप्नान्तं बुद्धान्तम् इत्यादिवत् बृहदारण्यकोपनिषदि स्वप्नान्तं बुद्धान्तम् एवं प्रयोगो वर्तते। तत्र अन्तशब्दः स्वप्नान्तम् इत्यत्र अन्तशब्दः स्वरूपार्थको भवति। स्वप्नस्वरूपम् इत्यर्थः। तत्र अन्तशब्दस्य अर्थः अवसानम् इति नास्ति, स्वरूपम् इत्येव अर्थः। तस्मात् खानिलाग्न्यब्धरित्री स्वरूपम् इत्यर्थः। अस्य जगतः स्वरूपं खानिलादयः। यद्वा अस्यैव अपरं व्याख्यानं क्रियते। खानिलाग्न्यब्धरित्री शब्देन पञ्चीकृतानि पञ्चमहाभूतानि उच्यन्ते। एतत् सर्वं नापेक्षितमिति मन्ये। एकः अर्थः अस्माकं पर्याप्तो भवति। खानिलाग्न्यब्धरित्र्यन्तं जगत् इत्युक्ते इदं जगत्, पञ्चभूतात्मकम् इदं जगत् यतः उद्गतं, यस्मात् परमात्मनः हरेः उद्गतम्। उद्गतम् इत्युक्ते उद्भूतम्, उत्पन्नम्। हरिः परमात्मा जगत्कारणं भवति। जगत्कारणत्वेन हरिः लक्षितो भवति। जगत्कारणत्वं हरेः कीदृशं? तत्र केचन परिणामवादिनः सन्ति, सांख्यादयः। ते चिन्तयेयुः हरिः एव स्वयं जगदाकारेण परिणमते इति केषाञ्चिदाशङ्का स्यात्। तदा आचार्यैरभिधीयते हरिः जगदाकारेण न परिणमते, किन्तु इदं जगत् विवर्तः इति। अस्माभिः परिणामवादः नाङ्गीक्रियते, किन्तु वयं विवर्तवादिनः। इदं जगत् ब्रह्मणः विवर्तः इति। तस्मात् विवर्तवादसिद्ध्यर्थम् अत्र दृष्टान्तः उपस्थापितो भवति। स्रक्फणीव इति। यथा स्रजि, कस्याञ्चित् स्रजि अथवा कस्याञ्चित् रज्जौ फणी नाम सर्पः यथा अध्यस्यते, तत्र रज्जुः अध्यस्यमानस्य सर्पस्य विवर्तोपादानं भवति।
न तो परिणाम्युपादानम्। उपादानम् उपादानकारणं द्विविधं भवति। परिणाम्युपादानं विवर्तोपादानम् इति। यदि किंचित् कारणं कार्यरूपेण परिणमते, किंचित् कारणं परिणामं प्राप्य कार्यं जनयति चेत् तत् परिणामी कारणम् इत्युच्यते। यथा क्षीरं परिणामं प्राप्य विकारं प्राप्य दधिरूपं कार्यं जनयति, तत्र परिणामो भवति। तत्र क्षीरं स्वीयेन रूपेण न तिष्ठति। यदा दधि उत्पद्यते तदा क्षीरं स्वीयं रूपं परित्यज्य एव दधिरूपेण परिणमते। किन्तु रज्जौ तथा न भवति। यदा तत्र सर्पो भवति तदा रज्जुः स्वीयं रूपं न परित्यजति। रज्जुः रज्ज्वात्मना एव तिष्ठति। रज्ज्वात्मना स्थित्वा एव सर्पाकारेण भासते। तस्मात् तादृशं कारणं विवर्तोपादानकारणम् इत्युच्यते। तथैव अत्रापि यदा वयं ब्रह्मणः परमात्मनः कारणत्वं ब्रूमः तदा अस्माभिः परिणाम्युपादानत्वं न विवक्षितं, किन्तु विवर्तोपादानत्वं विवक्षितम्। जगत् परमात्मनः विवर्तः इत्येव अस्माकम् अभिप्रायः। एतत् सूचयितुम् अयं दृष्टान्तः उपात्तः। सृक्फणीव इति। इत्युक्ते जगतः अधिष्ठानभूतं यद्ब्रह्म सः एव हरिः, सः एव अस्य ग्रन्थस्य विषयः। ध्वान्तच्छिदे अयं हरिः ध्वान्तच्छिद भवति। ध्वान्तम् अज्ञानं छिनत्ति इति ध्वान्तच्छित्। तस्मै ध्वान्तच्छिदे। अज्ञाननाशकः अयं हरिरेव। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता इति गीतोक्तेः। सः एव हरिः ज्ञानरूपेण अस्माकं मनसि स्थित्वा अज्ञानं नाशयति। तस्मात् ध्वान्तच्छिदे नमः। अपि च अयं हरिः परोक्षो न भवति। यद्यपि अज्ञानिभिः परोक्षत्वेन अयं हरिः परोक्षत्वेन अवगम्यते, तथापि वस्तुतः अयं परोक्षो न भवति, किन्तु नित्यापरोक्षरूप एव भवति, प्रत्यगात्मरूप एव भवति। तस्मादुच्यते बुद्धिसाक्षिणे इति। बुद्धेः साक्षिभूतः प्रत्यगात्मा त्वं पदार्थः अयं हरिः एव। तस्मै तादृशाय प्रत्यगात्माभिन्नाय हरये नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम
ॐ शान्तिः शान्तिः शान्तिः।